विष्णु विष्णुसहस्रनामस्त्रोत्र संकल्प श्री हो सहस्त्र विष्णु मंत्रस्य भगवान वेदव्यास ऋषि श्रीकृष्ण परमात्मा देवता अनुष्टुप छंद अमृता शुद्ध भव भाणुरीति बीज देवकीनंदन सृष्टेति शक्ति ही। तीसा मासा मघ सामेति हृदय शङ्खभृन्दकीचक्रिति किलकं शारङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिः अक्षोभ्य इति कवचम् उद्भवः क्षोभणो देव इति परमो मन्त्र श्रीमहाविष्णुप्रीत्यर्थं जपे तुलसीदलार्पणे विनियोगः ध्यानं महा शशाङ्कचक्रम् सकिरीटकुण्डलां सपीतवस्त्रां सरसीरुभीक्षणं सहारवक्ष स्थलकोस्तु वश्यां नमामि विष्णुं शिरसा चतुर्भुजं शन्ताकारं भुजगशैनं पद्मनाभां सुरेशाम् विश्वाधारं गगनसदृशं मेघवर्णां शुभाङ्गं लक्ष्मीकान्तं कमलनयनं गम्यं वन्दे विष्णुं भवहरां सर्वलोकैकनाथम् मात्रेण जन्म संसार बंदनाच्यते नमस्मे विष्ण प्रभ विष्णवे, विष्णवे नम समूताय भूप्रते अनेकय विष्णवे प्रभविष्णवे वेशम पाए नवाच शुत्रुवा धर्मशेषेण पावना चर्वश युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरुवाच किमेकं देवतं लोकं किं वाप्येकं परायणं स्तुवन्तकं कमर्जन्त प्राप्नुयोर्मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मत किं जपन्मुच्यते जन्तो जन्तुर्जन्मसंसारबन्धनात् विष्म उवाच जगत्प्रभुं देव मनन्तं पुरुषोत्तमं स्तुवननाम सहस्रेण पुरुष सततोत्थितः तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स तु वनम यमयमश्च च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षमस्तु वननित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं मद्भूतं सर्वभूतभूद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेरचेन्दरः सदा परमं यो महतेजः परमं यो महतपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवतां देवतानां च भूतानां ओऽव्ययः पिता यत सर्वा भूतादीयुगागे यस्मश प्रलय यान युगक्षे तस्क प्रधान से जगन्नाथ से भूपते विष्णुनां सहस्रम मे षणु पापयापह यानी नामानि गुणा विख्याता महात्मनः